ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ನಾಳೆಯಿಂದ ಪುಷ್ಯ ಮಾಸ ಶುರುವಾಗುತ್ತದೆ ಹಾಗಾಗಿ ಇವತ್ತು ಮಾರ್ಗಶಿರ ಮಾಸದ ಕೊನೆಯ ದಿನ ಈ ದಿನವು ಶನಿವಾರದ ದಿನ ಬಂದಿರುವುದರಿಂದ ಇಂದು ನಾವು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ವಜ್ರಕವಚ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಮಾರ್ಕಂಡೇಯ ಮುನಿಗಳು ಬರೆದಿರುವುದು ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಆಪತ್ತು ಮತ್ತು ದುಃಖಗಳ ವಿರುದ್ಧ ಕವಚ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಅಪಾರ ಧನಲಾಭವಾಗುತ್ತದೆ ಮತ್ತು ಮಾಡುವ ಎಲ್ಲ ಕೆಲಸದಲ್ಲೂ ಸಫಲತೆ ದೊರೆಯುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಕಣ್ಣಿನ ದೃಷ್ಟಿಯನ್ನು ಉತ್ತಮವಾಗಿಡಲು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ವಾರಕ್ಕೆ ಎರಡು ಬಾರಿ ಕಿತ್ತಳೆ ಹಣ್ಣನ್ನು ತಿನ್ನಿ ಕಿತ್ತಳೆ ಹಣ್ಣಿನಲ್ಲಿ ವಿಟಮಿನ್ ಎ ಮತ್ತು ವಿಟಮಿನ್ ಸಿ ಹೆಚ್ಚು ಪ್ರಮಾಣದಲ್ಲಿರುತ್ತದೆ ಹಾಗಾಗಿ ಈ ಹಣ್ಣು ಕಣ್ಣು ದೃಷ್ಟಿಯನ್ನು ಉತ್ತಮವಾಗಿಡುತ್ತದೆ ನಿಮಗೆ ಶೀತ ಮತ್ತು ನೆಗಡಿ ಇದ್ದರೆ ಈ ಹಣ್ಣನ್ನು ಆ ಸಮಯದಲ್ಲಿ ಸೇವಿಸಬೇಡಿ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಸರ್ವತ್ರ ಸರ್ವಕಾಲೇಶು ಮಂಗಾಭಾಜಿರೀಶ್ವರ पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा <ívot》> पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाश्वरः पालयेन् मांसदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् मां सदा कर्मा साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजा पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन् सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बानिरीश्वरः पालयेन् मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु